कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भावं भवामि सहितं नमामि भावं भवामि सहितं नमामि। सर्वेभ्यः नमो नमः। मम नाम कल्याणी नायक। अहम केन्द्रीय संस्कृत विश्वविद्यालय श्री महाराज रणवीर सिंह परिसरस्य शिक्षाशास्त्री द्वितीय वर्षस्य छात्रा अध्यापिका अस्मि। मम विषयम् आसीत् अधिगन्तुः मैत्रीपूर्णमूल्याङ्कन प्रक्रियायाः विकासः अनुप्रयोगश्च। अधिगमप्रक्रियायां मूल्याङ्कनस्य विशिष्टानाम् अस्ति। परम्परागतमूल्याङ्कनं प्रायः भयं दण्डं च उत्पादयति, किन्तु मैत्रीपूर्णमूल्याङ्कन प्रक्रियायाः छात्राणां कृते अनुकूलं सहयोगात्मकं च वातावरणं निर्माति। अस्यां प्रक्रियायां छात्राः स्वाभाविकरूपेण स्वज्ञानं कौशलं च अभिव्यक्तुं शक्नुवन्ति। मैत्रीपूर्णमूल्याङ्कन प्रक्रियायाः अर्थः। मैत्रीपूर्णमूल्याङ्कन नाम एषा प्रक्रिया यत्र शिक्षकः छात्रः सह मित्रवत् व्यवहारं कृत्वा तेषाम् अधिगमस्य मूल्याङ्कनं करोति। अत्र न केवलं परिणामः अपितु अधिगमप्रक्रिया अपि महत्त्वपूर्णं भवति। मैत्रीपूर्णमूल्याङ्कन प्रक्रियायाः विकासः। मैत्रीपूर्णमूल्याङ्कन प्रक्रियायाः विकासः शिक्षाक्षेत्रे नवीनदृष्टिकोणस्य परिणामः अस्ति। प्राचीनकाले केवलं लिखितपरीक्षाः प्रमुखाः आसन्। अनन्तरं शिक्षाविधिः ज्ञातवन्तः यत् छात्राणां समग्रः विकासः आवश्यकता अस्ति। तेन सह निरन्तरमूल्याङ्कनं, सहभागिता, प्रतिक्रिया इत्यादीनि तत्त्वानि समाविष्टानि अभवत्। आधुनिकशिक्षायां CCE इति पद्धतिः अपि अस्यैव उदाहरणम् अस्ति। मैत्रीपूर्णमूल्याङ्कन प्रक्रियायाः विशेषता: भयरहितं वातावरणं, छात्रकेन्द्रितता, निरन्तरं मूल्याङ्कनं, सकारात्मक प्रतिक्रिया। अनुप्रयोगः। एप्लिकेशन्। मैत्रीपूर्णमूल्याङ्कनः प्रक्रियायाः विविधेषु प्रकारेषु उपयुज्यते। कक्षाचर्चा, क्लास डिस्कशन्, समूहकार्य, ग्रुप वर्क, परियोजनाकार्य, प्रोजेक्ट वर्क, मौखिकपरीक्षा, ओरल असेसमेंट, सहयोगी मूल्याङ्कन, पीर असेसमेंट। अस्यां प्रक्रियायां शिक्षकः छात्राणां प्रगतेः निरन्तरं प्रक्रियायां निरीक्षणं लाभः: छात्राणाम् आत्मविश्वासः वर्धते, अधिगमस्य रुचिः उत्पद्यते, रचनात्मकता वर्धते, शिक्षक-छात्रयोः सम्बन्धः सुदृढः भवति। अतः स्पष्टं भवति यत् मैत्रीपूर्णमूल्याङ्कन प्रक्रिया अधिगमस्य गुणवत्तां वर्धयति। एषः